नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषशास्त्रे ज्योतिषयोगः एव वयं चर्चां कुर्मः। अत्र च दिग्ग्रहयोगे अद्य चन्द्रमन्दयोः दिग्ग्रहयोगः कीदृशः भवति इति विषयः एव अहं पठामि। सार्किर् पुनर्भूसुदम् इत्येव प्रकरणं भवति। सार्किः अर्किणा सह इत्यर्थः। अर्कस्य पुत्रः अर्की, सूर्यपुत्रः शनि। अर्किणा शनिपुत्रेण साकं चन्द्रः पुनर्भूसुदं जनयति। यः नरः पुनर्भूसुदः तादृशं सुदं नरम् अस्मिन् योगे जनयति इत्यर्थः। अत्र पुनर्भू इत्यस्य स्त्रियः पुनर्विवाहजातः इत्यर्थः। सः पुनर्विवाहे द्वितीयविवाहे जातः पुत्रः भवति इति अस्य प्रकरणस्य अर्थः। धन्यवादः।